ఓం నమో నారాయణాయ మన వేదశక్తిలో డివోషనల్ ట్రీ ఛానల్ ద్వారా ప్రతినిత్యం మనం అనేక విశేష మంత్రాలన్నీ కూడా వింటున్నాం ఈరోజు నుండి ఇరవై ఏడు రోజుల పాటు మన జీవితాన్ని అత్యంత ప్రభావితం చేసేటటువంటి ఇరవై ఏడు మహానక్షత్రాల యొక్క విశేష మంత్రాలని మనం వినబోతూ ఉన్నాం श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओ अथ नक्षत्रसूक्तम् ॐ अथ विशाखानक्षत्रं ध्यानम् इन्द्राग्ने शुभदौ विशाखा देवते उभौ नमाम्येकरथारूढौ वराभीतिकराम्बुजौ विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः अथ विशाखानक्षत्रमन्त्रः ॐ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्नि कृणुताम् तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्ने विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नु विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ॐ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नु ददा मराति विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्याम् नमः ओ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्ने कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नुदता मरातिम् विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ॐ दूरमस्मच्छत्रभो यन्तु भीताः कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञं पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशौ शत्रो न पबाधमानौ अपक्षुधन्नुदता मरातिं विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ओ दूरमस्मच्छत्रवयन्तु भीताः तदिन्द्राग्नि कृणुताम् तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ओम् दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे भुवनस्य गोपौ विशो च शत्रो न पबाधमानौ अपक्षुधन्नुददामरातिम् विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्याम् नमः ओ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्ने कृणुताम् तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपौ विशो शत्रो न पबाधमानौ अपक्षुधन्नुदता मरातिं विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ॐ दूरमस्मच्छत्रवयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रू नपबाधमानौ अपक्षुधन्नुदता मरातिम् विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ॐ दूरमस्मच्छत्रवयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञं पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नु विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ॐ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नुदता मराति विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्याम् नमः ओ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्ने कृणुताम् तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नुदता मरातिम् विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्याम् नमः ॐ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु पश्चात् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रो नपबाधमानौ अपक्षुधन्नु ददा मरातिं विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ओ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्नि कृणुताम् तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपौ विशो शत्रो न पबाधमानौ विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ओ दूरमस्मच्छत्रवयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नु ददा मरातिम् विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ओ, ओ... दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्ने कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नुदता मरातिम् विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्याम् नमः ॐ दूरमस्मच्छत्रवयन्तु भीताः तदिन्द्राग्ने कृणुताम् तद्विशाखे तन्नो देवा अनुमदन्तु पश्चात् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपौ विशो शत्रो न पबाधमानौ अपक्षुधन्नुदता मरातिं विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ओ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नुदता विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्याम् नमः ॐ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्ने विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नु ददा मराति विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ओ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्ने कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ विशाखा मरातिम् विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्याम् नमः ॐ दूरमस्मच्छत्रभो यन्तु भीताः हृदिन्द्राग्नि कृणुताम् तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञं पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशौ च शत्रो न पबाधमानौ अपक्षुधन्नुदता मरातिं विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ओ, ओ। दूरमस्मच्छत्रवयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नु विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्याम् नमः ॐ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्ने विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नु ददा मराति विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्याम् नमः ओ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्ने कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशोच शत्रो न पबाधमानौ अपक्षुधन्नुदता मरातिम् विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ॐ दूरमस्मच्छत्रभो यन्तु भीताः कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञं पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशौ शत्रो न पबाधमानौ अपक्षुधन्नुदता मरातिं विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ओ, ओ। दूरमस्मच्छत्रवयन्तु भीताः तदिन्द्राग्नि कृणुताम् तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ शत्रो न पबाधमानौ विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्यां नमः ॐ दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपौ विशो च शत्रो न पबाधमानौ अपक्षुधन्नुदता विशाखानक्षत्रदेवाभ्याम् इन्द्राग्निभ्याम् नमः ओ, ओ। दूरमस्मच्छत्रभोयन्तु भीताः तदिन्द्राग्ने कृणुताम् तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात्पुरस्तादभयन्नो अस्तु విశాఖే గోపౌ నక్షత్రావింద్రాగ్ని విశాఖ నక్షత్రదేవాభ్యాం ఇంద్రాగ్నిభ్యాం నమ ఈ నక్షత్ర మంత్రాలన్నీ కూడా నక్షత్ర సూక్తం కింద ఒక సమూహంగా మీకు అందించబడుతూ ఉన్నది ఈ నక్షత్ర మంత్రాలు ప్రతినిత్యం డివోషనల్ ట్రీ ఛానల్ యూట్యూబ్ ఛానల్ ద్వారా అలాగే ఇందులో ఉన్నటువంటి ఫేస్బుక్ మరియు వాట్సాప్ లింక్ ద్వారా ప్రతినిత్యం మీరు పొందవచ్చు మీ ఇంట్లో మీ నక్షత్రము మీ పిల్లల నక్షత్రాలు మీ పెద్దల నక్షత్రాలు ఎవరిదైనా కావచ్చు ప్రతివి కూడా మన జీవితంలో అత్యంత ప్రభావితం చేసేటటువంటి శక్తి నక్షత్రాలకు మాత్రమే ఉన్నది ఈ నక్షత్రాలే పన్నెండు రాశులుగా విభజించబడి నవగ్రహాల శక్తితో ప్రతి నిత్యం మన మీద ప్రభావితం చేస్తూ ఉంటాయి అటువంటి విశేషమైన నక్షత్ర సూక్తాన్ని మీకు వేద సూక్తి అందిస్తూ ఉన్నది అందరూ చక్కగా ఆదరించి ఆ నక్షత్ర దేవతల యొక్క అనుగ్రహాన్ని పొందగలరు